ॐ श्री दुर्गायै नमः। अधश्री दुर्गा सप्तशती तृतीयोऽध्याय। जानम् ॐ भुजद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थितम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुर सेनानीश्चिक्षुरः कोपाजयौ योद्धुमदाम्बिकां सा देवीं शरवर्षेण ववर्ष समरे सुर यदा मेरुगिरेव शृङ्गं तोयवर्षेण तोयद तस्य चित्वा ततो देवी लीलयैव सरोत्करान् जगान तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुः सज्जो ध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वा नमासुगै सच्चिन्नधन्वा विरदो हतास्वो हतसारथी अभ्यधावत तां देवीं खड्गचर्मधरोऽसुर सिंहमाहच्च खड्गेन तीक्ष्णधारेण मूर्धनीम् आजगान भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पपाल नृपनन्दन ततो जग्राह शूलं सा कोपादरुणलोचन चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुर जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चतां तच्छूलं स तदा तेन नीतं स च महासुर हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दन सोऽपि शक्तिं मुमोचाद देव्यास्तामम्बिका द्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वित चिक्षेप चामरशूलं बाणैस्तदपि साचिनत् ततः सिंहः समुत्पच्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणां युज्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् कमुत्पच्य निपच्य च मृगारिणां करप्रहारेण शिरश्चामरस्य पृथक् कृत्वम् बुधग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतं
बाष्कलं बिन्दिपालेन बाणैस्ताम्रं तदान्धकम् उग्रास्यमुग्रवीर्यं च तदैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरीं बिडालस्यासिना कायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्ये यमक्षयम् एवं संक्षीयमाने तु स्वसैन्ये महिषासुरः माहिषेन स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तदा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काञ्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमदानीकमभ्यधावत सोऽसुर सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्य कुरक्षुन्नमहीतल शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुन्ना महीतस्य व्यसीर्यतां लाङ्गूलेनाहतश्चाब्दी प्लावयामास सर्वतः दुतशृङ्गविभिन्नाश्च खण्डं खण्डं युयुर्गना श्वासानिलास्ता शतसो निपेतुर्नभसोऽचला इति क्रोधसमाद्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदा करोत् साक्षिप्त्वा तस्य वैपास्यं तं बबन्धमहासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृदे ततः सिंहो भवत्सज्जो यावत्तस्याम्बिकाशिर चिनत्ति तावत्पुरुष खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकै तं खड्गचर्मणा सार्धं ततः सोऽभून्महागज करेण च महासिंहं तं चकर्ष जगज्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तदैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननद्द चासुरः सोऽपि बलवीर्यमदोद्धत विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरं देव्युवाच गज्ज गज्ज क्षणं मूढमधु यावत् पिबाम्यहं मयि त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवता ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् तदा
अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृत अर्धनिष्क्रान्त एवासौ युज्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षं च परं जग्मु सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गं दर्वपतयो संहृतुश्चाप्सरो गणाः ॐ नमश्चण्डिकायै इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः।